अथ नवमोऽध्यायः। अवजानन्ति मां मूढा। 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 मानुषीं तनुमाश्रितं। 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 अवजानन्ति मां मूढा। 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 मानुषीं तनुमाश्रितं। परं भावमजानन्तो। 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 मम भूतमहेश्वरं। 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 परं भावमजानन्तो। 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 महेश्वरं। परं भावमजानन्तो। मम भूतमहेश्वरं। परं भावमजानन्तो। मम भूतमहेश्वरं। परं भावमजानन्तो। मम भूतमहेश्वरं। परं भावमजानन्तो। मम भूतमहेश्वरम्। महेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितम्। परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो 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 मोघज्ञानाविचेतसः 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 मोघाशा मोघकर्माणो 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 मोघज्ञानाविचेतसः मोघाशा मोघकर्माणो। मोघज्ञानाविचेतसः। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः। राक्षसीमासुरीं चैव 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 प्रकृतिं मोहिनीं श्रिताः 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 प्रकृतिं मोहिनीं श्रिताः। राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः। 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 राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ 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 महात्मानस्तु मां पार्थ। दैवीं प्रकृतिमाश्रिताः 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 दैवीं प्रकृतिमाश्रिताः। महात्मानस्तु मां पार्थ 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 दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो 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 भजन्त्यनन्यमनसो। ज्ञात्वा भूतादिमव्ययम् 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 ज्ञात्वा भूतादिमव्ययम्। भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् भजन्त्यनन्यमनसो। ज्ञात्वा भूतादिमव्ययम्। भजन्त्यनन्यमनसो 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 ज्ञात्वा भूतादिमव्ययम्। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः। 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 भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम्। सततं कीर्तयन्तो मां। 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 यतन्तश्च दृढव्रताः। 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 सततं कीर्तयन्तो मां। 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 यतन्तश्च दृढव्रताः। सततं कीर्तयन्तो मां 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 यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या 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 नित्ययुक्ता उपासते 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 नित्ययुक्ता उपासते। नमस्यन्तश्च मां भक्त्या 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 नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये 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 यजन्तो मामुपासते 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 यजन्तो मामुपासते। ज्ञानयज्ञेन चाप्यन्ये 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 यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन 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 बहुधा विश्वतोमुखम् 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 बहुधा विश्वतोमुखम्। एकत्वेन पृथक्त्वेन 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 बहुधा विश्वतोमुखम्। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। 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 एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावमजानन्तो मम भूतमहेश्वरम्। मोघाशा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनीं श्रिताः। महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः। भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः। नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते। एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम्।